Name is Raj. I am going to tell Bhagavad Gita slokas. Evam satata yuktaye bhaktastvām paryupasate echāpyaksharam avyaktam teshām ke yoga vittamaha nayanam chindanti sastrani nayanam dahati pavakaha na chainam kledayantyāpaha न शोषयति मारुतः अन्नाद् भवन्ति भूतानि पर्जन्यादन्न संभवः यज्ञाद् भवति पर्जन्यो यज्ञकर्मा समुद्भवः न त्वेवाहं जातु नासं न त्वं नेमे जनाधिपा न चैवा न भविष्यामः सर्वे वयम् अतः परं भोगेश्वर्यप्रसक्तानां तया पहृतचेतसां व्यवसायात्मिकबुद्धिः समादौ न विधीयते बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वम् इति समहात्मा सुदुर्लभ अनन्याश्चिन्तयन्तो मां ये च न पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् दोषानन्वशोचस्त्वां प्रज्ञावादं शभाषसे गतासु न गतासूंश नानुशोषन्ति पण्डितः यत्र योगेश्वर कृष्ण यत्र पादोदनुदनः तत्र श्रीविजयो भूतिर् ध्रुवा नीतिर्मतिर्मम मात्रा स्पर्शास्तु कौन्तेय शीतोष्णा सुखदुःखदा आगमापायिनो नित्यां तां स्थितिक्स्व भारत यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्। या विनयसम्पन्ने ब्राह्मणे गविहस्तिनि सुनीचैव स्वपाके च पण्डिता समदर्शिनः शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योतिर्नमोऽस्तुते रामस्कन्दं हनुमन्तं वैनतेयं मृकोदरं शयने स्मरे नित्यं दुःस्वप्नं तस्य नश्यति। ॐ नमो भगवते महासुदर्शन वासुदेवाय धन्वन्तरे अमृतकलशहस्ताय सर्वभयविनाशाय सर्वरोगनिवारण्ये त्रैलोक्यपतये त्रैलोक्यनितये श्री महाविष्णुस्वरूपा धन्वन्तरये नमः। थैंक यू।